अखिलभुवनजन्मस्थेमभङ्गादिलीले विविधभूतौरातरक्षैकदीक्षे श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् शेमुषी भक्तिरूपा श्रीभाष्यकाराः भगवत बादरायण सूत्रजातस्य व्याख्यारूपम् इदं भाष्यं रचयामास। तत्र आरम्भे भगवत्प्रार्थनारूपं मङ्गलं रचयति। इदं मंगलपद्यम् आत्मसिद्धौ यामुनमुनिभिः रचितं पद्यम् अनुसरति। अयं भाष्यग्रन्थः सिद्धित्रयस्य विवरणरूपः विस्तारः इति प्राचीनैः उच्यते। सिद्धित्रये यामुनाचार्यैः यद्युक्तं तत्सर्वं विवरीतुं श्रीभाष्यकारैः अयं ग्रन्थः प्रारब्धः। सिद्धित्रये सूत्रव्याख्यानं नास्ति, अत्र सूत्रव्याख्यानमस्ति। सूत्रव्याख्यानमुखेन सिद्धित्रय सिद्धान्तं श्रीभाष्यकारः विवृणोति। सूत्रव्याख्यानं यदा क्रियते तदानीं श्रुतिव्याख्यानमपि कर्तव्यं वर्तते। श्रुतेः उपब्रह्मणभूतं गीताशास्त्रम्, श्रुतेः उपब्रह्मणभूतं सूत्रजातञ्च। तर्हि यदा सुसिद्धान्त विवरणं प्रारीप्सितं तदा श्रुतिव्याख्यानं कर्तव्यम् आपतति। श्रुतिव्याख्यानं विना सुसिद्धान्त ख्यापनं न भवति। सुसिद्धान्तो नाम भाष्यकार सिद्धान्तो न, श्रीधर सिद्धान्तः, भगवतः सिद्धान्तः। भगवतः यत्र तात्पर्यं वर्तते तत्तात्पर्यं भगवता रामानुजेन विव्रियते। तावदेव सुलभतया अयं ग्रन्थस्य सारः भगवतः यत् तात्पर्यं तत्तात्पर्यं विवरीतुम् अयं ग्रन्थः। श्रुतेः तात्पर्यं नाम भगवतः तात्पर्यम्। एवञ्च श्रुतिस्मृत्यादिषु उक्तमर्थं भगवता तदनुसारिभिः सेनापतिप्रभृतिभिः यो निर्णयः विहितः स निर्णयः भाष्यकारैः एकत्रीकृतः। अयमेव सारः अस्य ग्रन्थस्य। आत्मसिद्धौ एतादृशश्लोकः वर्तते। प्रकृति पुरुषकाल व्यक्तमुक्ता यदिच्छाम् अनुविदधति नित्यं नित्यसिद्धैः अनेकैः स्वपरिचरण भोगैः श्रीमति प्रीयमाणे भवतु मम परस्मिन् पूरुषे भक्तिभूमा इत्यस्ति। तं ग्रन्थम् अत्र श्रीभाष्यकाराः स्मारयन्ति इति स्थितिः। न केवलं तत् अस्मिन् भाष्ये तत्र
सिद्धित्रय सूक्तिः अनुसन्धीयते। न केवलं तत् सिद्धित्रय पंक्तिच्छायया पंक्तिरचना अत्र दृश्यते। अतोपि अयं श्रीभाष्यग्रन्थः सिद्धित्रयस्य विस्ताररूपः इति अस्माभिः निर्णयितुं शक्यते। कुतः एवं भाष्यकारैः कृतम् इति चेत् अयं श्रीभाष्यग्रन्थः सूत्रव्याख्यानरूपोऽपि प्राचीन ऋषिसम्प्रदायम् अनुसरति। स्वकपोलकल्पितरीतिः अत्र नास्ति। प्राचीन ऋषिसम्प्रदायो नाम बोधायन टङ्क कुहदेव प्रभृति सिद्धान्तः। तं सिद्धान्तं स्थापयितुं प्रवृत्तेन भाष्यकारेण स्वाचार्यस्य सम्मतिः स्वीकर्तव्या वर्तते। तर्हि ऐककण्ठ्यं प्राप्नोति। प्राचीन ऋषिसम्प्रदायः रक्षितः वर्तते। नाथ यामुनादि सिद्धान्तोऽपि रक्षितः वर्तते इत्युक्तौ प्राचीन ऋषिसम्प्रदायः नाथादीनां सिद्धान्तस्य भिन्नौ न भवतः इति एतावान् उपोद्घातः अत्र अपेक्षितः। स्वयं तत्र टीकाकारैः तत्र सुदर्शनाचार्यैः इदम् उक्तमस्ति। तत्र ऋषेः अभिप्रायं तत्र ऋषिरेव वेत्ति इत्युक्तवान्। अत्र ऋष्यभिप्रायः प्रतिज्ञातः इति च अग्रे श्रुतप्रकाशिकायाम् उक्तमस्ति। एवञ्च अस्मिन् ग्रन्थे स्वकपोलकल्पितं किमपि नास्ति। अत एव अस्माभिः एवम् उच्यते, श्रीभाष्यकारसिद्धान्ते एकैकोऽप्यंशः श्रौतः। कोऽपि प्रमेयविशेषः एतादृशः नास्ति श्रौतस्य अर्थस्य निर्वहणार्थं कल्पितः। पश्यन्तु, गुणगुणिनोः तादात्म्यम् इति परे वदन्ति। गुणगुणिनोः अभेदः भेदाभेदो वा इति अन्ये वदन्ति। श्रीभाष्यकारसिद्धान्ते गुणगुणिनोः तादात्म्यम् इति न स्वीक्रियते। तत्र भेदः वा न स्वीक्रियते, अभेदो वा न स्वीक्रियते, परन्तु भेदः स्वीक्रियते। कस्सम्बन्धः इति पृच्छमाणे स्वभावाख्यस्वरूपसम्बन्धः, अपसद्भावः इति स्वरूपसम्बन्धः एव तत्र स्वीक्रियते। तेन किं ज्ञायते इति चेत् भाष्यकारसिद्धान्तः कुत्रापि कल्पितः नास्ति। स्वभावस्तु न कल्प्यते अस्माभिः। तादात्म्यम् इति चेत् कल्प्यते, भेदाभेदः इति चेत् कल्प्यते इति स्थितिः। एतावान् उपोद्घातः अत्र भवतु। तदेव अत्र श्रुतप्रकाशिकायाम् उक्तमस्ति, परमर्षिप्रणीतानि व्याख्येयानि तेषाञ्च महर्षिप्रणीतानि व्याख्यानानि सन्ति चेत् तान्येव अनुरोद्धव्यानि। न हि अनृषेः सूक्ष्मदर्शित्वम्, ऋषेः अभिप्रायम् ऋषिदेव स्वतो वेदितुमर्हति, न तु जडमतिः इतरो जनः। ऋषिवचसामेव अभिन्नकर्तृकाणां विधः विरोधे पूर्वपक्ष अभिप्राय वैभववादादिभिः अविरोधो नेयः। भिन्नवक्तृकाणां तु विरोधे दुष्परिहरे युक्तियुक्तं ग्राह्यमिति न दोषः। ये पुनः सन्त्यपि तानि अनादृत्य व्याख्येयान्तराणि व्याख्यानान्तराणि च तद्विरुद्धानि रचयन्ति, तेषाम् आग्रह गृहीत हृदयत्वे पंडितमानित्वे पाण्डित्यख्यापनपरत्वे च तत्प्रवृत्तिरेव प्रमाणम्। इतरेषाञ्च व्याख्यातॄणाम् आर्षव्याख्यान अतिलङ्घित्वम्
उपासात् त्रैविध्यात् सर्वत्र प्रसिद्धोपदेशात् भूमा संप्रसादात् अध्युपदेशात् दहर उत्तरेभ्यः इत्यादिषु स्पष्टतरम् इह तु वृत्त्यनुसारः प्रतिज्ञातः न च तत्प्रतिज्ञानम् अहृदयमेव इति शङ्कनीयम् दुष्परिहर बाधक अनुपलम्भात् इति कश्चित् ग्रन्थः तत्र आचार्यैः श्रुतप्रकाशिकाचार्यैः अत्र रचितः वर्तते। अयं ग्रन्थः अस्माकं सिद्धान्तस्य सारं वदति, भगवतः भाष्यकारस्य प्रवृत्तिं वदति। इतः परं श्लोकार्थं पश्यामः। अखिलभुवनजन्मस्थेम भङ्गादिलीले अस्मिन् मंगले प्रार्थना लभ्यते इति मया उक्तम्। परन्तु आचार्याः इष्टदेवता उपासनरूपं मङ्गलम् इति लिखितवन्तः। इदं मङ्गलम् इष्टदेवता उपासनरूपं नास्ति, इष्टदेवता उपासन आशीर्वादरूपं भवति। भवतु मम परस्मिन् शेमुषी भक्तिरूपा, भक्तिरूपा शेमुषी मम भगवती परस्मिन् पुरुषे श्रीनिवासे भवतु इति तत्र आशासनं क्रियते। एवञ्च इष्टदेवता नमस्कारः अत्र प्रार्थ्यते इति मया प्रथमतः उक्तम्। तत्रापि दोषः नास्ति, विरोधः नास्ति। कथम् इति चेत् अत्र द्विविधव्याख्यानं कर्तुं शक्यते। अत्र व्याख्याने द्वैविध्यं वा त्रैविध्यं वा चातुर्वैविध्यं वा दोषाय न भवति यावत्पर्यन्तं श्रीभाष्यकार आशयः अनुसृतो भवति। भाष्य अनुसारः अस्माकम् अपेक्षितः। भाष्य विरोधेन क्रियते चेत् सर्वथा तुच्छं भवति। भाष्यकार हृदयानुसारि व्याख्यानं तु कर्तुं शक्यते। भवतु मम परस्मिन् शेमुषी भक्तिरूपा, शेमुषी नाम ज्ञानं, भक्तिरूपं ज्ञानं मम भवतु। तर्हि तु भक्तिरूपं ज्ञानं मोक्षसाधनम् इति श्रीभाष्यकारसिद्धान्तः। तत् मनसि निधाय भक्तिरूपं ज्ञानं मम भवतु इति तैः प्रार्थितम् इति व्याख्यातुं शक्यते। इदं व्याख्यानं सर्वथा उचितम्। परन्तु एवमपि वक्तुं शक्यते, अयं तु ग्रन्थः, ग्रन्थरचनारम्भे भाष्यकारैः किमर्थं तत्प्रार्थ्यते? ग्रन्थरचनकाले उपासनं तु नास्ति, ग्रन्थरचनानन्तरमेव उपासनं भवति। ग्रन्थरचनं तु भगवत्कैङ्कर्यरूपं किञ्चित्, तद् उपासनारूपं नास्ति। तर्हि किं कर्तव्यम् इति चेत् भक्तिः नाम भगवती प्रीतिविशेषः। तत्र ऐकान्तिकप्रीतिविशेषः, सः प्रीतिविशेषः मम भवतु। यया भक्त्या अहम् इमं ग्रन्थं तत्र पूरयिष्यामि इत्यपि अर्थवर्णनं कर्तुं शक्यते, इत्यपि अर्थवर्णनं कर्तुं शक्यते। तर्हि प्राचीनैः भक्तिशब्दस्य उपासनपरत्वेन व्याख्यानं कुतः कृतम्? प्रश्नस्तु उचितः किल, उपासनपरत्वेन व्याख्यानं कुतः कृतम् इति चेत् तत्र प्राचीनाः एवं चिन्तयन्ति, तत्र उपासनरूपं यत् ज्ञानं भवति तदेव अन्ततो गत्वा अस्माकम् अपेक्षितम्। श्रीभाष्यं रचयन्ति, शिष्यान् पाठयन्ति भाष्यकाराः, अनन्तरं किं करिष्यन्ति? भक्तिरूपम् उपासनम् अवलम्बन्ते। तदनन्तरं तत्र भक्तिरूप उपासनम् इति चेत् वयं सर्वे प्रपन्नाः किल इति, प्रपन्यते प्रपत्तिरपि भक्तिरेव।
न्यासविद्या इत्युच्यते। सा कश्चित् विचारः भवतु, परन्तु न्यासविद्या भक्तिः। तत्र न्यासविद्या 32 विद्यासु अन्तर्गता वर्तते। वयं सर्वे षठकोपमुनि सम्प्रदायस्थाः सर्वेपि प्रपन्ना एव, प्रपन्ना अपि भक्ता एव, प्रपन्ना अपि उपासका एव इति चेत् तर्हि ताम् उपासनां प्रार्थयते भगवान् भाष्यकारः इत्यपि वक्तुं शक्यते। यदा ततो गत्वा मोक्षार्थम् इयं विद्या। अस्तु, अत्र चत्वारः अंशाः सन्ति, चत्वारः पादाः सन्ति। अखिलभुवनजन्मस्थेमभङ्गादिलीले विनतविधभूतौ व्रातरक्षैकदीक्षे श्रुतिशरसि विदीप्ते ब्रह्मणे श्रीनिवासे भवतु मम परस्मिन् शेमुषी भक्तिरूपा। प्रथमपादेन भगवतः उत्कर्षः उच्यते, जगत्कारणत्वम् उच्यते। द्वितीयपादेन तस्य मोक्षप्रदत्वम् उच्यते। तृतीयपादेन विनतविविधभूतौ व्रातरक्षैकदीक्षे विनतविविधभूतौ व्रातरक्षैकदीक्षे द्वितीयपादः। श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिवासे इत्यनेन तत्र भगवतः तत्र वेदान्तवेद्यत्वम् उच्यते। चतुर्थपादेन तत्र उपासनं प्राप्स्यते। तत्र परस्परं सङ्गतिरपि वर्तते। जगत्कारणम् एव उपास्यं, कारणं तु ध्येयः इति श्रुतिरस्ति। जगत्कारणमेव उपास्यम्। अतः प्रथमपादेन जगत्कारणत्वम् उक्तम्। द्वितीयपादेन किम् उक्तम्? मोक्षप्रदत्वम् उक्तम्। किमर्थं मोक्षप्रदत्वम् उक्तम् इति चेत् जगत्कारणत्वे मोक्षप्रदत्वमपि अन्तर्गतम् इति सूचयति। जगत्कारणत्वे मोक्षप्रदत्वमपि अन्तर्गतम् इति सूचयितुं द्वितीयपादः। तर्हि किमर्थं वक्तव्यं द्वितीयपादेन इदं? जगत्कारणत्वम् उक्तं चेत् सर्वं भवता उक्तं तत्र 45 सूत्राणि सन्ति। सर्वेषां सूत्राणाम् अर्थः अत्र भवता नोक्यते, संक्षेपेण किल वक्ष्यते। तर्हि इदमपि न वक्तव्यं, मोक्षप्रदत्वं न वक्तव्यं, ज्ञायते किल इति चेत् इदं शास्त्रं मोक्षशास्त्रम्। अतः मोक्षस्य प्राधान्यमस्ति। जगत्कारणत्वे मोक्षप्रदत्वम् अन्तर्गतं चेदपि अस्य शास्त्रस्य महिमा कः? मोक्षप्रदत्वप्रख्यापनमेव। अस्तु, तृतीयपादेन किम् उच्यते? वेदान्तवेद्यत्वम् उच्यते। श्रुतिशिरसि विदीप्ते इति। कुतः इति चेत् सः परमात्मा वेदान्तवेद्यः, वेदान्तैकवेद्यः, उपनिषदैकगम्यः इति तत्र प्रतिपाद्यते। ज्ञातं वा? उपनिषदेकगम्यः इति अत्र प्रतिपाद्यते। उपनिषदेकगम्यः इति प्रतिपादनेन किम् आयाति इति चेत् शास्त्रैकगम्यः शास्त्रगम्यश्च। शास्त्रभिन्नेन ज्ञातुं न शक्यते, शास्त्रेण ज्ञातुं शक्यते। तर्हि सः तादृशः भगवान् प्रामाणिकः शास्त्रबोध्यत्वात्। अस्माभिः कल्पितः भगवान् नास्ति। भवतु मम परस्मिन् शेमुषी भक्तिरूपा इत्यनेन तत्र तादृशे जगत्कारणभूते मोक्षप्रदे पुरुषे भक्ति प्रार्थ्यते इति। इतः परम् अखिलभुवनजन्मस्थेमभङ्गादिलीले इत्यस्ति किल? तत्र
न खिलम अखिलम अशेषम इत्यर्थः। अशेष भुवनम नाम कार्यवर्गः भवतीति भुवनम। अशेष कार्यवर्ग हेतुत्वम। हेतुत्वम सृष्टि स्थिति लय हेतुत्वम। यतो वायुमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्ति अभिसंविशन्ति। यत् प्रयन्ति इति शत्रन्त प्रयोगः। यत् प्रयन्ति सन्ति अभिसंविशन्ति। तेन सृष्टि स्थिति लय कारणत्वं लब्धम्। तत्र किम् उक्तं भगवता अस्मिन् ग्रन्थे मया इतः परं भगवच्छब्देन भाष्यकारः एव उच्यते। तत्र भगवता उक्तमस्ति भङ्गादिलीले इति। भङ्गशब्देन लयः उक्तः। आदिशब्देन किम् उक्तम् इति चेत् एवञ्च आदिशब्देन किम् उक्तम् तत्र अन्तर्यमनम् तत् अत्र वक्तव्यमस्ति। आदिशब्देन अन्तर्यमनम् अन्तर्यामित्वम् अन्तःप्रवेशः एकः विषयः तदनन्तरं नियमनम् तदुभयमपि एकीकृत्य भगवता अन्तर्यामित्वम् इत्युच्यते। आदिशब्देन अन्तर्यामित्वं वक्तव्यम्। भवता इदं न प्रष्टव्यं भोः अन्तर्यामित्वमपि सृष्टिस्थिति लय हेतुत्वे अन्तर्गतं किल इति। सत्यम् अन्तर्गतमेव यतः स्थितिहेतुत्वं नाम अन्तर्यामित्वप्रयुक्तमेव। भगवान् यदि अस्माकम् अन्तर्यामी न भवति तदानीं स्थितिः न भवति। वासुदेवस्य वीर्येण विधृतानि महात्मनः। भगवान् अन्तः प्रविश्य यदि न तिष्ठति तदानीं जगतः स्थितिः नास्ति। स्थितिर्नाम उत्तरकाल अनुवृत्तिः। तथापि आदिशब्देन विशेषरूपेण अन्तर्यामित्वं विवक्षितम्। इदम् अन्यदपि वक्तव्यम्। मोक्षप्रदत्वमपि यद्यपि सृष्टिकारणत्वे तत्र लयकारणत्वे अन्तर्गतम्। भङ्गो नाम नित्यनैमित्तिकप्राकृतलयः अत्र विवक्षितः। नित्यलयः नैमित्तिकलयः प्राकृतलयः। नैमित्तिकलयः नाम इदानीं जायमानः तदा तदा यो नाशः सः। प्राकृतलयः भवति। प्राकृतलयः सः भवितुमर्हति। नैमित्तिकलयः निमित्ते सति लयः। नित्यलयः नाम अनावृत्तिशब्दादित्युक्तः लयः मोक्षः। तर्हि मोक्षस्य लयान्तर्भावेपि शास्त्रस्य परमप्रयोजनत्वात् अत्र स नान्तर्भावितः इति श्रुतप्रकाशिका। ज्ञातं वा? जगदुद्भव स्थिति प्रणाश संसार विमोचनादयः जगज्जन्म स्थितिध्वंस महानंदैक हेतवे इति पूर्वाचार्यैः तत्र भणितं वर्तते। मया प्रथमतः उक्तमेव पुनः स्मार्यते। अयं ग्रन्थः सर्वोऽपि पूर्वाचार्यग्रन्थानुसारी ग्रन्थः। तर्हि पूर्वाचार्यग्रन्थः एव पठितुं शक्यते। भाष्यकारेण भगवता किमर्थमिदं लिखितम् इति चेत् तत्र तु विस्तरः नास्ति, स्पष्टप्रतिपत्तिः नास्ति इति आचार्याणाम् अभिप्रायः। अस्तु, भङ्गादिलीले इत्यस्ति। लीलाशब्दस्य कोऽर्थः इति चेत् स्वयं प्रयोजन व्यापारः लीला इत्युच्यते। अत्र लीला शब्दार्थः तत्त्वटीकायां द्रष्टव्यः वर्तते।
स्वयं प्रयोजन व्यापारः लीला इत्युक्तौ इदं राजा कन्तुकादि आरम्भं करोति। कन्तुकादि आरम्भो नाम ज्ञायते किल, क्रीडाकार्यं करोति, तेन को लाभः तस्य। राजा राज्यशासनं करोति, तत्र तस्य कश्चित् लाभः वर्तते। राज्यशासनं करोति चेत् तेन फलं लभ्यते। परन्तु सायङ्काले कन्तुकादिभिः क्रीडां करोति, क्रीडैव प्रयोजनम् इत्युच्यते। परन्तु तत्त्वटीकायां तत्र व्याख्यानं कृतमस्ति, स्वयं प्रयोजनव्यापारः इति प्राचीनैः लिखितमस्ति। स्वयं प्रयोजन इत्यस्य व्यापार एव प्रयोजनमिति नार्थः। व्यापार एव प्रयोजनमिति नार्थः। यतः लीला आनन्दविशेषः भवति। व्यापारेण कश्चित् आनन्दविशेषः भवति। स्वयं प्रयोजन इत्यनेन किम् उच्यते चेत् तत्र कश्चित् आनन्दविशेषः वर्तते, यः तावत् अन्यार्थव्यापारेण न भवति। अयमाशयः तत्र भगवान् परिपूर्णः, स्वच्छन्दः, अन्येन प्रेरितः सन् सृष्टिस्थित्यादिकं न करोति। अन्येन प्रेरितः सन् यः कार्यं करोति, अस्वतन्त्रः कार्यं करोति चेत् तानि लीला नास्ति। एवं रीत्या तत्र स्वयं प्रयोजन शब्दार्थः अस्माभिः ज्ञातव्यः। वयं सर्वे प्रारब्धकर्मणा प्रेरिताः सन्तः कर्म कुर्मः, अथवा आचार्यप्रेरिताः वयं किञ्चित् कार्यं कुर्मः, अथवा केनचित् प्रयोजनेन प्रेरिताः वयं पठनादिकं कुर्मः। इदं सर्वं लीला न भवति। इदं सर्वं लीला न भवति। किञ्चित् प्रयोजनम् अनुद्दिश्य, प्रयोजनं नाम आनन्दव्यतिरिक्त प्रयोजनम् अनुद्दिश्य यो व्यापारः क्रियते स व्यापारः लीला। एतादृश परिष्कारः भगवद्व्यापारे एव भवति, अस्माकं संसारिणां व्यापारे न भवति। अखिलभुवनजन्म स्थेमभङ्गादिलीले। अथ कश्चित् प्रश्नः क्रियते, अखिल इति कुतः उक्तम्, निखिल इति वक्तुं शक्यते किल इति चेत्, अखिल इत्युक्तौ भवतां कः क्लेशः इति चेत्, अमानोनाः प्रतिषेधवचनाः इत्यस्ति। इति प्रतिषेधवचनं महत् महीयः महत् शास्त्रं भगवता आरभ्यते, आरभ्य इति कुतः लिखति चेत् तथा नास्ति। इति निषेधवचनम् अस्ति चेदपि प्रतिषेध्यं किमिति द्रष्टव्यम्। प्रतिषेध्यप्रधानः प्रतिषेधवचनः। तत्र अखिल एवम् उच्यते इति मन्यते। अकल्याणगुणगणः इति आरभ्यते इति मन्यताम्। तर्हि प्रतिषेध्यं किं वर्तते, कल्याणगुणजातम्। तदानीं तु महती आपत्तिः भवति, महती विपत्तिर्भवति। परन्तु अत्र तु प्रतिषेध्यांशः कः, खिल शेषप्रतिषेधः क्रियते। अतः प्रतिषेध्यदृष्ट्या प्रतिषेधकवचनस्य दोषावहत्वं वा गुणावहत्वं वा, अत्र तु गुणावहत्वमेव इति एकं समाधानं। द्वितीयं समाधानं कैयटेन महाभाष्यव्याख्याने उक्तमस्ति, ऐति भगवतो नारायणस्य अभिधानम् इति। भगवतः नारायणस्य अभिधानं भवति, नाम भवति इति। किमर्थं तेन उक्तम्, अथ शब्दानुशासनम् इत्यत्र मङ्गलं नास्ति किल इति चेत्, इति भगवतो नारायणस्य अभिधानं अभिधता भगवता
किं नाम मङ्गलं न कृतम् इति तेन पृष्टम्। तादृशं वाक्यं तत्र प्रयुक्तम्। अतः भगवान् अपि एतत् मनसि निधाय भगवद्वचनं प्रथमतः भवति। अक्षराणां प्रथमः वर्णः भवति अकारः। लोकस्य सर्वस्य प्रथमः भवति तत्र श्रीपतिः। अतः प्रथमवर्णम् उच्चारयिता भगवता भगवत्स्मरणं कृतम्। अखिलभुवनजन्मस्थेमभङ्गादिलीले स्थेमा नाम स्थितिः। तत्र स्थितिः इत्यर्थः पृथ्वादिभ्यः इमनिज्वा इति सूत्रेण ष्ठा धातुः, ष्ठा गतिनिवृत्तौ इति धातुः। तदनन्तरं तत्र इदं भवति इमनिच् प्रत्ययः। पृथ्वादिगणे अयं शब्दः वर्तते। अतः इमनिच् प्रत्ययः भवति स्थेमा स्थितिः इति। स्थेमशब्दस्तावत् सर्वैरपि प्रयुज्यते। तत्र मुरारिः अनर्घराघवे निस्थेमानः दशाननकीर्तयः इत्युक्तवान्। जयतीर्थैरपि स्थेमशब्दप्रयोगः कृतः, अप्पयदीक्षितैरपि स्थेमशब्दप्रयोगः कृतः। एवञ्च सर्वैरपि वेदान्तिभिः काव्यकारैरपि स्थेमशब्दप्रयोगः क्रियते। परन्तु मध्यकाले स्थेमशब्दः युक्तो वा न वा इति विचारः आगतः। परन्तु सर्वैरपि क्रियते स्थेमशब्दप्रयोगः। अखिलभुवनजन्मस्थेमभङ्गादिलीले विनत विविधभूतौ व्रात रक्षैकदीक्षे विनताः विशेषेण नताः। णमु प्रह्वत्वे इति धातुः। विशेषेण नताः, विशेषेण नताः नाम प्रपन्नाः। सर्वेपि नताः एव भवन्ति। विशेषेण नताः के भवन्ति? प्रपन्नाः भवन्ति। विनतः विविधभूतौ व्रातः। विनतः विविधभूतौ व्रातः। विविधानि भूतानि। भूतशब्दस्तावत् चेतनपरः। सर्वत्र अचेतनवाचि शब्द असंहिव्याहारे भूतशब्दः चेतनपरः। सर्वभूतहिते रतः। तत्र भूतशब्दः चेतनपरः, अचेतनविशिष्टचेतनपरः। आकाशं भूतम् इति प्रयुज्यते चेत् तत्र भूतशब्दः केवल आकाशपरः, चेतनपरः नास्ति। विनतानि विविधानि भूतानि। विविधानि भूतानि तत्र बहवः तत्र भवन्ति किल चेतनाः। तेषां व्रातः। व्रातः नाम समूहः। तत्र व्रातो नाम समूहः। विनत विविधभूत व्रात रक्षैकदीक्षे। तत्र वैविध्यं कथम् एतेषाम् इति चेत् ब्रह्मचारी भवति। भवन्तः ब्रह्मचारिणः, केचित् गृहस्थाः, केचित् वानप्रस्थाः। ऊर्ध्वरेतसु च शब्दैः इति सूत्रे तत्र सन्न्यासिनः अपि सन्ति इति भगवता बादरायणेन कथितं वर्तते। एवञ्च तत्र बहवः सन्ति आश्रमभेदेन। देवाः मनुष्याः इति भेदेन, तथैव जन्मवृत्तगुणैश्च भिन्नाः भवन्ति। विनत विविधाः चेतनाः। भवतः जन्म भिन्नरूपं, मम जन्म भिन्नरूपं, मम गुणाः भिन्नाः, भवतः गुणाः भिन्नाः, भवतां वृत्तं भिन्नं, मम वृत्तं भिन्नं। विविधभूत व्रातः, तेषां समूहः। तत्र विनतशब्देन विशेषेण नताः विवक्षिताः इत्युक्तं किल।
तत्र विशेषेण न तत्त्वं किम् चेत् सर्वेपि लोके भगवती रतिमन्तः एव वर्तन्ते, भगवद्भक्ता एव भूरि जनाः दृश्यन्ते, परन्तु अत्र विशेषेण नताः न्यासविद्यानिष्ठाः तत्र अथवा न्यासविद्याभिन्न उपासनानिष्ठा तथा उपासनानिष्ठाः अत्र विवक्षिताः, एकान्तिनः परमैकान्तिनः विवक्षिताः। विनत विविधभूत व्रात रक्षैक दीक्षे, तेषां रक्षा अस्य एका दीक्षा, रक्षायाम् एकदीक्षा, दीक्षा शब्देन अत्र व्रतम् उच्यते। सामान्यतः दीक्षा शब्दः उपदेशपरः, चिन्तामणौ दीक्षा शब्दः सिद्धांत दीक्षा गुरुः इत्युक्ते अत्र दीक्षा शब्दः उपदेशपरः, अत्र तु दीक्षा शब्दः व्रतपरः। ददामि एतद् व्रतं मम, ददामि बुद्धियोगं तम्, अहं स्मरामि मद्भक्तम् इति वराह वाक्यं किल, वराहवाक्ये तथा वर्तते। एवञ्च भगवतः दीक्षा, कः दीक्षा व्रतं कीदृशम् इति चेत् अयम् उपासकः, अयम् प्रपन्नः, अयम् उपासकः, अयम् शरणागतः, अयम् अन्यरूपेण उपासकः, आहत्य मम भक्तः परमैकान्ती, अस्य फलदानं मम कार्यम्, द्विधा मया फलदानं कर्तुं शक्यते। अयम् भक्तः, अयम् शरणागतः, अस्य अहं मोक्षं ददामि। मोक्षं ददामि इति कथं मोक्षं दास्यति? अस्य भगवत् साक्षात्कार प्रतिबन्धकम् एतत् निवर्तनं करोति। निवर्तनं क्रियते चेत् सः तु मुक्तो भविष्यति, ज्ञातं वा? भगवत् साक्षात्कार प्रतिबन्धक निवृत्तिं करोति चेत् अयं मुक्तो भविष्यति, तत्कार्यं भगवान् करोति। विनत विविधभूतौ व्रात रक्षैक दीक्षे, रक्षा नाम मोक्षः, मोक्ष एव रक्षापदेन उच्यते। अत्र इदं स्वारस्यमस्ति, आस्फोटयन्ति पितरः प्रवर्तन्ति पितामहाः, वैष्णवो नः कुले जातः तनः संकारयिष्यति, पशुर्मनुष्यः वा ये च वैष्णव संश्रयाः तेनैव ते प्रयास्यन्ति तद्विष्णोः परमं पदम् इत्यादिकम् अत्र विवक्षितम्। अस्तु, अत्र भूतौ व्रातः इत्यस्ति किल, भूतसम्बन्धी व्रातः इत्यर्थः। शरणागतिः न केवलं मनुष्याणां पशुआदीनां भवति। प्राचीनकाले आचार्याः एवं कुर्वन्ति, यथा शरणागति अनुष्ठानं क्रियते तथा गृहे गौः वृद्धा जाता, तस्याः मुमुक्षुता अस्ति इति मन्यता, तस्मिन् समये तस्यापि शरणागतिं कुर्वन्ति। न एतावत्कालपर्यन्तं भगवत्कैङ्कर्ये यथा वयं भवामः तथा सा गौरपि भवति, क्षीरदानादिना सा गौरपि भवति, तस्याः अपि भगवत्प्राप्तिः अपेक्षिता। अस्तु, अत्र कश्चित् प्रश्नः, ब्राह्मणसमाजः इत्युक्तौ तत्र ब्राह्मणानां समाजः भवति। अत्र भूतौ व्रातः इत्युक्तौ किम् आयाति? कश्चित् वैष्णवः विनत विविधभूतेषु अन्तर्गतः, तत्सम्बन्धी या गौः धेनुः तस्या कथं ग्रहणं भवति? ब्राह्मणसमाजः इत्युक्तौ अब्राह्मणः तत्र अन्तर्गतो वा इति चेत् तत्र एवम् उच्यते श्रुतप्रकाशिकाचार्यैः, राजपरिषदि इति दृष्टान्तः स्वीक्रियताम्। राजपरिषदि राजभिन्नोऽपि भवति, तद्वत् अत्रापि वक्तुं शक्यते इति स्थितिः।
अत्र रक्षैकदीक्षे इत्यत्र दीक्षाशब्दस्य सङ्कल्पः इति अर्थवर्णनं कृतम् आचार्यैः। अप्यहं जीवितं जह्याम् इति अत्र रामायणश्लोकः सर्वेपि अत्र ग्राह्यः। रामायणं किमुच्यते शरणागतिशास्त्रम् इत्युच्यते। अभयप्रदानं तत्र प्रधानः अंशः। अतः श्रीमद्रामायणं सर्वमपि अत्र अस्माभिः तत्र शरणागतिशास्त्रत्वेन स्वीक्रियते किल। अतः अत्र सर्वमपि स्वीकर्तव्यं। परन्तु एतद् वैशिष्ट्यं वर्तते। वेदान्तदेशिकैः अभयप्रदानसारे ददाम्येतद् व्रतं मम इति ग्रन्थः मोक्षप्रतया व्याख्यातः इति केचित् ब्रुवन्ति। अत्रापि श्रुतप्रकाशिकायां मोक्षप्रतये व्याख्यातः वर्तते। परन्तु मम अभिप्रायः वर्तते ददाम्येतद् व्रतं मम इति सर्वसाधारणं। यतः प्रपत्तिस्तावत् सर्वफलदायिनी। यद्यत् फलार्थं प्रपत्तिः क्रियते तत्सर्वमपि फलं प्रपत्त्या लभ्यते। यः परमैकान्ती वर्तते सः मोक्षं विना अन्यत् न चिन्तयति, भगवत्पादं विना अन्यत् न चिन्तयति। परन्तु पश्यन्तु, उपासकः वर्तते। उपासकः मामेव प्रपद्यन्ते माया एतां तरन्ति इत्यस्ति। सः प्रपत्तिम् अनुतिष्ठति, सः मोक्षार्थं प्रपत्तिं नानुतिष्ठति। यद्यपि सः महान् परमैकान्ती अस्ति, मोक्षभिन्नं सः न वाञ्छति, परन्तु प्रपत्तिं किमर्थं करोति? उपासननिष्पत्त्यर्थं मया उपासनं क्रियते। गीतायां तथैव भगवता व्याख्यानं कृतमस्ति। मया उपासनं क्रियते, उपासनस्य निष्पत्तिः अपेक्षिता। उपासने निष्पन्ने किल अनन्तरं मोक्षः भविष्यति। उपासनं मम बहुकालात् जन्मजन्मान्तरात् मया तत्र उपासनं क्रियते, परन्तु उपासननिष्पत्तिः न जाता। अतः अन्यगतिर्नास्ति, भगवतः शरणागतिः क्रियते। अतः ददाम्येतद्व्रतं मम इति तु सर्वफलसाधारणम्। अत्र आचार्यैः, श्रुतप्रकाशिकाचार्यैः मोक्षविषयतया योजनं कृतमस्ति। यथा तदेव उत्तमं प्रयोजनम्। अस्तु, विनतविधभूतं व्रातरक्षैकदीक्षे इदानीम् एतावत्पर्यन्तं किं ज्ञातं? भगवान् सर्वोत्तमः, सकलकल्याणगुणाकरः, जगत्कारणं, मोक्षप्रदः इति ज्ञातम्। तत्र जगत्कारणत्वं मोक्षप्रदत्वं च राज्ञः छत्रचामरवत् असाधारणं चिह्नम् इत्याह श्रुतप्रकाशिका। अस्तु, किं प्रमाणं भगवतः विषये? श्रुतिशिरसि विदीप्ते। श्रुतिशिरसि बहु स्वारस्यं। भगवता किम् उक्तं? श्रुतौ ज्ञाते इति वक्तव्यम्। श्रुतिशिरसि इत्युक्तम्। ज्ञाते इति वक्तव्ये दीप्ते इत्युक्तम्। दीप्ते इति वक्तव्ये विदीप्ते इत्युक्तम्। अस्य श्लोकस्य प्रायः 80-100 श्लोकाः तत्त्वटीकायां व्याख्यारूपेण वर्तन्ते। तदुपरि गद्यभागोऽपि वर्तते। गद्यभागस्य श्लोकभागस्य सम्बन्धः नास्ति। अखिलेत्यादिभाष्यस्य 10 अर्थान् अविदध्महे विषयादित्रिकस्योक्तिः प्रथमं प्रतिपाद्यते इत्यारभ्य महान् व्याख्याप्रपञ्चः। अस्तु, वयं श्रुतप्रकाशिकाम् अनुसृत्य यावत् अपेक्षितं वदामः। अत्र पश्यतु, श्रुतौ इति कुतः उक्तं चेत् श्रूयते नित्यमिति श्रुतिः। अतः वेदस्य अपौरुषेयत्वम् उक्तम्। स्वत एव प्रामाण्यं लब्धं वेदस्य। अपौरुषेयत्वात् पुरुषस्य प्रमादः, आलस्यम्, अज्ञानम् अशक्तिः, करणापाठम्, एते दोषाः भवन्ति। एते दोषाः अत्र
न भवन्तीति सूचनार्थं श्रुति शब्दः प्रयुक्तः प्रमाणे वैशिष्ट्यं प्रदर्शितम् अस्तु श्रुतौ इति वक्तुं शक्यते किल वेदान्तानाम् उपनिषदः उपनिषदः कुत्र सन्ति वेदे एव सन्ति तर्हि श्रुति शिरसि इति कुतः उक्तम् इति चेत् भोः ऋग्वेदे यजुर्वेदे सामवेदे सर्वत्र भगवान् कल्याणगुणाकरः उक्तः परन्तु उपनिषत्सु विशेषेण सः उक्तः आपोहिष्ठां यो भवः तानो उद्देय साधना इत्युक्तौ तत्र जलदेवता शरीरकत्वेन भगवान् तत्र प्राप्यते अत्र तावत् अनन्यपरत्वं लभ्यते उपनिषदः साक्षात् भगवन्तं प्रतिपादयन्ति अतः विशेषेण दीप्ति अत्र अन्योपि अर्थः उच्यते क्षुद्रफलं भवति स्वर्गादिकं क्व नाकपृष्ठगमनं पुनरावर्त्य लक्षणम् इत्युक्तम् तादृशक्षुद्रफलादिप्रतिपादनार्थं क्षुद्रफलादिप्राप्त्यर्थं यागादिकं प्रतिपादितं पूर्वकाण्डे परन्तु उत्तरकाण्डे स्वयं प्रयोजनभूतः भगवान् प्रतिपादितः भगवानेव प्रयोजनं तत्र तु स्वर्गप्रयोजनं पशुप्रयोजनं भूतिप्रयोजनम् अन्यद्वितीयं प्रयोजनम् अत्र तु यः पदार्थः सिद्धपदार्थः ज्ञायते स एव प्रयोजनम् श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिवासे इत्यस्ति ब्रह्मणि श्रीनिवासे इत्यस्ति किल तत्र छागो वा मन्त्रवर्णादिति न्यायः अत्र प्रतिपादितः इति वदन्ति एवम् आशयः सामान्यवाचकशब्दानां विशेषवाचकपदसाधुव्याहारे तत्र पर्यवसानम् परस्मिन् ब्रह्मणि श्रीनिवासे अत्र पृच्छेयुः को नाम छागपशुन्यायः इति एवमुच्यते पूर्वमीमांसाशास्त्रे छागपशुन्यायः वर्तते छागो वा मन्त्रवर्णादिसूत्रम् पशुना यजेते इति वाक्यमस्ति तेन पशुना यागः कर्तव्यः इति पशुद्रव्यमिति सामान्यतः पशुः इत्युक्तौ कः इति न ज्ञायते किल छागस्य वपायः मेधसः इति मन्त्रवर्णः अनेन मन्त्रवर्णेन सः पशुः छाग एवेति ज्ञायते सामान्यविशेषन्यायः ब्रह्मणि श्रीनिवासे इति कथनेन श्रियःपतिरेव अत्र ब्रह्मशब्दार्थः इति ज्ञातः श्रियःपतित्वं भगवतः असाधारणं लिङ्गम् क्रीस्तते लक्ष्मीश्च पत्न्यौ इति श्रुतिः वदति किल अतः श्रियःपतित्वलिङ्गेन ब्रह्मत्वं कुत्र लब्धं चेत् तत्र श्रीनिवासे एव लब्धम् केवलं तत् जन्माद्यधिकरणे भगवता इदमपि प्रतिपादितम् श्रियःपतिः यः वर्तते तत्र परब्रह्मत्वम् उक्तमिति उपलक्ष्याकारः कः देवदत्तस्य केदारः इति यत्र अयं सारसः सः देवदत्तकेदारः इति तत्र पूर्वप्रतिपन्नाकारः केदारत्वम् उपलक्षणं भवति काकः सारसः उपलक्ष्याकारः कः देवदत्तीयत्वं देवदत्तकेदारत्वं तद्वत् पूर्वप्रतिपन्नाकारः सामान्यतः श्रियःपतित्वम् पूर्वप्रतिपन्नाकारः श्रियःपतित्वम् तत्र ब्रह्मत्वम् उच्यते केन लक्षणेन जगज्जन्मादिकारणत्वेन उपलक्षणेन
ज्ञायते वा? अतः श्रियपतित्वं तावत् भगवतः असाधारणधर्मः, यो धर्मः अन्यासु व्यक्तिषु नास्ति। ब्रह्मणि श्रीनिवासे, ब्रह्मणि श्रीनिवासे इत्यस्ति किल, तत्र विशेषवाचकं पदं किमस्ति चेत् ब्रह्मणि इति विशेषवाचकं पदं, श्रीनिवासे इति विशेषणवाचकपदं। तत्र महान् विचारः वर्तते। श्रीनिवासशब्दः विशेषसमर्पको वा ब्रह्मशब्दो वा इति। आचार्याणां सिद्धान्तः एवं वर्तते, तत्र ब्रह्मणि इति विशेषवाचकपदम्। ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् शेमुषी भक्तिरूपा, मम भक्तिरूपा शेमुषी भवतु इति। इदमपि ब्रह्मशब्दस्य विशेषवाचकत्वे नियामकम्। शेमुषी भक्तिरूपा इत्युक्तं किल, भक्तिरूपा शेमुषी सामान्यवाचकशब्दः शेमुषी शब्दः, सः विशेष्यवाचक इति स्वयं भगवता सूचितमस्ति, भक्तिरूपा शेमुषी। तद्वत् ब्रह्मणि श्रीनिवासे। एतावान् अंशः तत्र उक्तः वर्तते। अत्र परस्मिन् इति अंशः परत्वसूचकः। केचित् वदन्ति इदं ब्रह्म वर्तते, एतद् ब्रह्मापेक्षया अपि अतिरिक्तं किञ्चिदस्ति, तस्य नाम परब्रह्म इति। स्वयं सूत्रकारेण परमतस्येतोन्मानसम्बन्धभेदव्यपदेशेभ्यः इति अधिकरणे अयं विषयः निराकृतः, तथा अन्यप्रतिषेधादिसूत्रम्। यस्मात् परं नापरमस्ति किञ्चित्, यस्मान्नाणीयो न ज्यायोऽस्ति कश्चित् इति वर्तते। इदं वाक्यम् आश्रित्य तैः पृच्छ्यते, ततो इदं वाक्यं ततो इदुत्तरतरं तदरूपम् अनावयमिति वाक्यञ्च आश्रित्य विचारः कृतः। तत्र सिद्धान्तः भगवता प्रतिपादितः एवं, तत्र यः परमात्मा, यः जगत्कारणं, तदपेक्षया अन्यत् परं वस्तु नास्ति इति। तत् मनसि निधाय अत्र परस्मिन् ब्रह्मणि इत्युक्तं, ब्रह्मणि इत्युक्तमपि अलम्, परस्मिन् ब्रह्मणि इत्युक्तम्। अत्र सारः एवं वर्तते। 4 अध्यायाः, पूर्वद्विकम् उत्तरद्विकम् इति। पूर्वद्विकस्य अर्थः प्रथमपादेन संक्षिप्तः। जगज्जन्मादिकारणत्वं पूर्वद्विकस्य अर्थः, अयम् आशयः। कारणवादिवाक्यानां ब्रह्मणि समन्वयः, परमात्मनि समन्वयः प्रथमाध्यायार्थः। जगत्कारणत्वम् अत्र उक्तम्। जगत्कारणत्वं ब्रह्मणि समन्वेत्येव, ब्रह्मण्येव समन्वेति इत्युभयमपि प्रथमाध्यायेन उक्तम्। अखिलभुवनजन्मस्थेव बङ्गालिनीले इति कथनेन जगत्कारणत्वं तत्र स्थिरीकृतम् अस्ति सूचितम्। द्वितीयाध्यायः अविरोधाध्यायः, तत्र कोऽपि दोषः नास्ति। जगत्कारणत्वं यद्ब्रह्मणः कथितं, परमात्मनः कथितं, तत्र कोऽपि दोषः नास्ति, केनापि स्मृतिविशेषेण विरोधो नास्ति, तर्कैः विरोधः कर्तुं न शक्यते इति द्वितीयाध्यायेन उक्तम्। अध्यायद्वयार्थः प्रथमपादेन सङ्गृहीतः। द्वितीयपादेन किम् उक्तम् इति चेत् मोक्षप्रदत्वम् उक्तम्। तर्हि तृतीयाध्यायेन उपासनम् उक्तम्, चतुर्थाध्यायेन फलमुक्तम्। एतद्वयमपि विनतविविधभूतव्रातरक्षैकदीक्षे इत्यनेन सूचितम्। तत्र उपासनमपि सूचितम्, रक्षा इति पदेन फलमपि सूचितम्। तत्र अनन्तरं तृतीयपादः वर्तते किल। तृतीयपादेन किम् उक्तम् इति चेत्
तृतीयपादेन तत्र ब्रह्मणि प्रमाणमुक्तम्, चतुर्थपादेन तद् भक्तिस्वरूपं प्रार्थितम् इति स्थितिः वर्तते। एवं संग्रहेण श्लोकार्थः उक्तः। इतः परं पाराशर्य वचःसुधाम् उपनिषद्दुग्धाब्धिमध्योद्धृताम् इति श्लोकः। अत्र भगवता अस्य ग्रन्थस्य प्रवेशे भूमिका उच्यते। पाराशर्य वचःसुधाम् श्लोकार्थः एवं पाराशर्यः नाम सहोवाच व्यासः पाराशर्यः, सूत्रविशेषेण व्यासस्य पाराशर्यः इति। पाराशरः इत्युक्ते अन्यः अर्थः। पाराशर्यः नाम व्यासः, भगवान् व्यासः। तस्य वचः सुधाम्, तस्य वचः वाक्यम्, वचः सुधा। वचश्शब्दस्य अर्थे तात्पर्यम् वेदविद्यशास्त्रविद्यादाविव इति श्रुतप्रकाशिका। व्यासस्य वचसः अर्थम् तत्र आनयति भगवान्। तत्र केवलशब्देन किं क्रियते? वेदवित् इत्युक्तौ वेदार्थविदेव वेदवित्, वेदार्थविदेव वेदवित्। वचः सुधा इव उपमितसमासः। उपमितं व्याघ्रादिभिः सामान्य अप्रयोगे पुरुषव्याघ्रः, पुरुषः व्याघ्र इव, पुरुषव्याघ्रः इति श्रुतप्रकाशिका। उपमितसमासः महान् विचारः कृतः अत्र। सामान्य अप्रयोगे किल उपमितसमासः भवति। दुग्धाब्धि मध्योद्धृतत्वम्। अत्र पश्यतु, इदानीं सुधा नाम अमृतम्, दुग्धाब्धि क्षीरसमुद्रः, क्षीरसमुद्रमध्यात् उद्धृतम् अमृतम्। इदमपि उपनिषद्दुग्धाब्धि मध्योद्धृतम्। पाराशर्यवचः। व्यासः यथेष्टम् उक्तवान् वा? उपनिषद् उपब्रह्मणरूपं किल इति। उपब्रह्मणं नाम ज्ञायते वा? उपब्रह्मणं नाम विशदीकरणं, वेदार्थविशदीकरणं। तत्र स्वयं भगवता जिज्ञासाधिकरणे तत्र अवगत वेद तदर्थयाथात्म्यैः स्ववाक्यैः तत्र वेदार्थविशदीकरणम् इति लिखितमस्ति। इदम् उपब्रह्मणरूपम्। उपनिषद्दुग्धाब्धिमध्योद्धृतत्वम् अत्र अस्ति। संसाराग्निविदीपनव्यपगतप्राणात्व सञ्जीवनी इत्यस्ति। संसारः कश्चित् अग्निः, तेन अग्निना अग्नेः विदीपनम्, अग्नेः ज्वलनेन किं भवति? व्यपगतप्राणाः आत्मानः। एते संसारिणः व्यपगतप्राणाः, प्राणाः गता इव, तेषां सञ्जीवनी भवति सुधा। अमृतं दीयते चेत् पुनः तेषां तत् जीवनम् आगच्छति किल। तद्वत् व्यपगतप्राणात्मसञ्जीवनी इति पाराशर्यवचो विषयेपि वक्तुं शक्यते। कथम् इति चेत् अत्र एवं व्याख्यानम्।
संसाराग्नि विदीपनेन व्यपगत प्राणः नाम प्राणानां परमात्मा सर्वेषाम् आत्मनां प्राणः परमात्मा परमात्मा तावत् तत् दूरे गतः सर्वदा कश्चित् संसारकार्यमेव करोति चेत् भगवतः चिन्तनं कर्तुं तस्य समयः न भवति संसाराग्नि विदीपन व्यपगत प्राण तादृशः ये आत्मानः तेषाम् आत्मानां सञ्जीवनी भवति पाराशर्य वचस्तुधा भगवत् सान्निध्यम् आगच्छति पूर्वाचार्य सुरक्षितत्वम् पूर्वाचार्यैः टङ्क कुहदेव प्रभृतिभिः सुरक्षिता इयं वचस्तुधा भगवान् बादरायणः सूत्राणि प्रणिनाय सूत्राणि यदि बोधायनादि ऋषिभिः न व्याख्यातानि अभविष्यन् तर्हि सुरक्षितत्वं कथं भवति तेषां सूत्राणां पूर्वाचार्य सुरक्षिताम् तद्वत् तत्रापि अमृतविषयेपि पूर्वाचार्य सुरक्षितत्वं भवति तत्र पूर्वाचार्याः के इति चेत् तत्र कथञ्चित् पूर्वाचार्यशब्देन देवाः विवक्षिताः बहुमतिव्याघातदूरस्थिताम् तत्र पूर्वाचार्यसुरक्षिताम् इति कथनेनैव अर्वाचीनाः शङ्करादयः व्यावृताः पूर्वाचार्यसुरक्षिताम् पूर्वाचार्याः यदि न लिखेयुः शङ्करव्याख्यानमेव भविष्यति तच्च व्याख्यानम् यदि अस्माभिः तत्र पठ्यते तर्हि किं भविष्यति व्यपगतप्राणत्वं तथैव स्थास्यति व्यपगतप्राणात्मसञ्जीवनी तावत् किं भवति पाराचर्य वचस्सुधा तदानीं न भविष्यति अतः अर्वाचीनव्याख्यानं वारयितुं पूर्वाचार्य सुरक्षिताम् इति उक्तम् तर्हि पूर्वाचार्य सुरक्षिताम् बहुमतिव्याघातदूरस्थिताम् इति कुतः उक्तमिति चेत् मध्ये किं जातं बह्व्यः मतयः जातः यादवप्रकाशः भास्करः शङ्करः अनन्तरम् अन्ये च तत्र साङ्ख्यादयः ते यद्यपि व्याख्यानं न कुर्वन्ति ब्रह्मसूत्राणां तथापि वेदार्थस्य विपरीतव्याख्यानं वेदार्थ वैपरीत्यं कुर्वन्ति बह्व्यः मतयः तेन बहुमतिजालेन व्याघातः जातः बह्व्यः मतयः विविधाः मतयः विरुद्धाश्च मतयः विरुद्धमतिभिः ज्ञानैः इति एकः अर्थः अथवा बहुव्रीहिसमासः क्रियते चेत् बहुमतिभिः पुरुषैः व्याघातो जातः व्याघाते सति दूरस्थितत्वम् आगतं पाराशर्य वचस्तुधायाः तस्याः सुधायाः किं जातं परस्परकलहेन दूरस्थितत्वं जातम् अमृतकलशो जातः अमृतं तु अस्ति परन्तु भोक्तव्यं चेत् देवासुर सङ्ग्रामः जातः दूरस्थितत्वं जातम् तदानीं सः किं कृतवान् गरुडः पूर्वाचार्य सुरक्षिताम् बहुमतिव्याघातदूरस्थिताम् आनीतां तु निजाक्षरैः निज अक्षरैः गायत्री अवयवभूतैः अक्षरैः आनीताम् गरुडेन आनीताम् तत्र गरुडस्य छन्दोमयः इति नाम इत्युक्ते गरुडः विद्यादेवता वर्तते वेदान्तदेशिकानां गरुडस्य विद्यादेवता गरुडस्य तत्र विषये तपसः कृतं तेन तपसा सन्तुष्टः गरुडः हयग्रीवमन्त्रमुपदिदेश गरुडः विद्यादेवता भवतु इदानीं
निजाक्षरैः आनीताम् गायत्री अवयवभूतैः अक्षरैः आनीताम् इत्यस्ति। बहु स्वारस्यमस्ति। तत्र काचित् कथा वेदे दृश्यते षष्ठकाण्डे प्रथमप्रपाठके कद्रूस्तवे सुवर्णी च आत्मरूपैव अस्पर्धेताम् इत्यस्ति। तत्र कश्चित् राजा तस्य कद्रूः सुवर्णी इति तत्र किं भवति पत्नीद्वयं सा कद्रूः सुवर्णीम् अजयत् कद्रूः सुपर्णीं तत्र अजयत्। तदानीं तावत् सा तावत् तस्याः दासी जाता। तस्याः किञ्चित् साब्रवीत् तृतीयस्याः विदो दिविसो मस्तमाहार। तर्हि विमुक्तिः अपेक्षिता चेत् तृतीयस्याम् इतः दिवि स्वर्गलोके सोमः अस्ति सोम आहर तर्हि तु विमुक्तिः भविष्यति इत्युक्तवती। तदानीं किं जातम् सोमाहरणं कर्तव्यं। तर्हि किं कर्तव्यं गायत्री तृष्टुः जगति इति छन्दांसि भवन्ति। तेनात्मा निष्क्रीणेष्वेति यं वै कद्रुरसो सुपर्णी छन्दागं सुवर्णेया सा ब्रवीदस्मै पितरो पुत्रानुभृतस्तृतीयस्यामितो दिवसो मस्तमाहर तेनात्मा निष्क्रीणेष्वेति मा कद्रुरवोचदिति जगत्युतपतत्। प्रथमतः जगती गता जगती गता पराजयो जातः। अनन्तरं तृष्टुः छन्दः गतं पराजयो जातः। तत्र किं जातं गायत्री छन्दः यदा गतं तदानीं जयो जातः। तर्हि गायत्र्यां तावत् 4 एव अक्षराणि आसन्। पूर्वं जगती छन्दसि तृष्टुच्छन्दसि च पराजयप्राप्त्या अक्षरद्वयं गतम्। तदक्षरद्वयं तु कुत्र आसीत् तत्रैव आसीत् यत्र पराजयः प्राप्तः। सोमाहरणार्थं गते स्थाने तत्र पराजयः प्राप्तः किल तद् अक्षरद्वयं तत्रैव आसीत्। गायत्र्या जयः प्राप्तः किल अक्षरद्वयं च गायत्र्या दत्तम्। तर्हि गायत्र्याम् अष्टाक्षरत्वं सम्पन्नम्। इदानीं गायत्री अष्टाक्षरा भवति। गायत्री अष्टाक्षरा जाता। इदानीं ज्ञातं वा इति कथा। तर्हि अत्र कश्चित् प्रश्नः अस्यां कथायां तत्र सुपर्णी इति सुपर्ण्याः पुत्रेण आनीतम् अस्ति। गरुडः इति साक्षात् नास्ति। अस्तु गरुडः आनीतवान् इति गायत्री छन्दोः द्वारा आनीतवान् इति भवतु। परन्तु सोमं किल आनीतवान् अमृतम् आनीतवान् इति नास्ति किल इति चेत् भगवान् कीदृशः सर्वज्ञः पश्यन्तु। एकेन पदेन सर्वापि कथमत्र आनीतवान् भगवान्। कथमिति चेत् निजाक्षरैः इत्युक्तवान् अक्षरैः आनीतवान्। चतुरक्षरा सत्यजया अजया सा तु अजया आसीत्। गायत्री जेतुम् अशक्य। अजया इत्युक्तौ गेतुम् अयोग्या इति अर्थः। अजय्या इत्युक्तौ एव जेतुं त्रयजयौ शक्यार्थे जेतुम् अयोग्या भवतु विषय जयः अजय तत्र जेतुं न शक्यते इति कथनेन चतुरक्षरा सत्यजया इत्युक्ते किल निजाक्षरैः। गायत्री अवयवभूत अक्षरैः तत्र अमृतम् आनीतम् इत्युक्तम्। तत्र प्रश्नः भविष्यति अक्षरैः किम् आनीतम् इति चेत् तत्र अक्षरद्वारा किल वर्णनं कृतमस्ति। पूर्वं तु छन्दोद्वयं गतं तत्र अक्षरद्वयं किल गतं। चतुर्दशाक्षरा सति सः प्राप्यन्यवर्तत तस्यै 2 अक्षरे अनीयेताम्। चतुर्दशाक्षरा आसीत् अक्षरद्वयं गतम्
तदनन्तरं द्वादशाक्षर जात इत्यस्ति। एवञ्च निजाक्षरैः इति कथायाः सङ्ग्रहः कृतः। अनन्तरं सोमाहरणं किल तत्र उक्तमस्ति। अमृताहरणं भवता कथमिति चेत् सोमः एव अमृतम् इत्युच्यते। तदर्थं केचित् श्लोकाः गूढार्थसङ्ग्रहे लिखिताः सन्ति। सोमस्य अमृतत्वं भवति इति, सोमः अमृतमेव इति। तर्हि इदानीं मया सामान्यतः श्लोकार्थोऽपि उक्तः। आनीतां तु निजाक्षरैः सुमनसः, सुमनसः भौमाः, भौमाः भूमौ वर्तमानाः सुमनसः तत्र देवाः, भूमौ वर्तमानाः देवाः ब्राह्मणाः। पिबन्तु अन्वहम्, पिबन्तु अन्वहम् इत्यनेन किं जातं, सर्वग्रन्थापेक्षया भाष्यस्य उत्तमत्वं ज्ञापितम्। भाष्यते वासित्व प्रवृत्तित्वल् सर्वोत्कृष्टः अस्माकं कार्यविशेषः सः। तदेव खलु भाष्यकाराणाम् आज्ञा। तत् सूच्यते। भौमाः पिबन्तु अन्वहम्, प्रतिदिनं वेदवत् भाष्यस्य परिचर्या कर्तव्या इति। आनीतां तु निजाक्षरैः सुमनसः भौमाः। तत्र तु सुमनसः के वयं भौमाः सुमनसः, वस्तुतः सुमनसः देवाः। सुपर्वाणः सुमनसः इति कोशः, ते पिबन्तु अन्वहम् इत्युच्यते। अत्र इदानीं प्रश्नः, मया श्लोकार्थः वर्णितः प्रसङ्गेन। प्रश्नः, सामान्य अप्रयोगे इति सूत्रमस्ति। उपनिषद्दुग्धाब्धिमध्योद्धृतत्वादिरूपाः धर्माः, सामान्य धर्माः अमृतस्य वचसश्च ये भवन्ति ते सर्वे उक्ताः। तर्हि उपमितसमासः कथं भवति इति प्रश्नः। तत्र एकं समाधानं श्रुतप्रकाशिकाचार्यैः उक्तमिति कृत्वा अस्माभिः तथैव स्वीकर्तव्यम्। यतः ते पारदर्शिनः महान्तः, तैः बहु विचारः कृतः। कुतः तैः उक्तमिति स्वीकर्तव्यम् इति चेत्, कैयटेन भाष्याब्धिः क्वाति गम्भीरः इति प्रयुक्तम्। पश्यन्तु, अत्र सर्वत्रापि भाष्यं प्रसन्नगम्भीरम् इति रीतिम् अनुसरति श्रीभाष्यम्। भाष्यं तु सुलभं, प्रसन्नं भवति, परन्तु बहु गम्भीरं भवति किल। अखिलभुवनजन्मस्य बङ्गालीले इत्यस्य तु पञ्चनिमेषेषु व्याख्यानं कर्तुं शक्यते। एकसंवत्सरपर्यन्तं व्याख्यानं क्रियते चेदपि न पर्याप्तं भवति, प्रसन्नगम्भीरम्। कैयटेन तथा कृतं, भगवता अपि तथैव कृतम्। भाष्याब्धि क्वाति गम्भीरः इति वदति कैयटः महाभाष्यम् उद्दिश्य। तत्र भाष्याब्धिः इति प्रयुक्तम्, उपमितसमासः कृतः। क्वाति गम्भीरत्वं, क्वाति गम्भीरः इति लिखितमस्ति किल। सामान्य अप्रयोगे इति किल अस्ति, सामान्यप्रयोगः कृतः, तत्र कथम् इति प्रश्नः कृतः। भट्टोजीदीक्षितैरुक्तम्, अतिगम्भीरत्वम् इति धर्मः अत्र उक्तः, गम्भीरत्वादिधर्मस्तु नोक्तः। सामान्यधर्मः गम्भीरत्वरूपः, स तु नोक्तः। अतिगम्भीरत्वरूपधर्मः एव उक्तः। अतः सामान्य अप्रयोगे इत्यस्य अर्थः विवक्षितसामान्य अप्रयोगे इति। तद्वत् अत्रापि वक्तुं शक्यते इति एकं समाधानं। द्वितीयं समाधानं, वचस्सुधेव इत्युक्तं किल। वचसस्सुधामिति केचित् आचार्याः इति अत्रैव स्वप्रकाशिकाचार्यैः उक्तमस्ति। सा रीतिर्वा स्वीक्रियते, परन्तु तृतीया काचित् रीतिः वर्तते, मयूरव्यंसकसमासः इति। मयूरव्यंसकः, व्यंसकश्चासौ मयूरश्च मयूरव्यंसकः इति कश्चित् गणः वर्तते। तद्वत् तत्र मयूरव्यंसकगणे सः आकृतिगणः। निश्चप्रचम् इति शब्दः वर्तते किल। निश्चितं निश्चप्रचम्
इति तु मयूरविंशकसमासः एव। एवं तादृश निश्चितं च प्रचितं च निश्चप्रचम् तत्र एतादृशशब्दाः बहवः सन्ति। तद्गणे अयमपि शब्दः अन्तर्गतः, अतः मयूरविंशकादिगणे पठितत्वात् समासः इत्यपि वदन्ति। भवतु भगवद् बोधायन कृतां विस्तीर्णां ब्रह्मसूत्रवृत्तिं पूर्वाचार्याः सञ्चिक्षिपुः तन्मतानुसारेण सूत्राक्षराणि व्याख्यास्यन्ते। भगवद्बोधायन कृतां विस्तीर्णां ब्रह्मसूत्रवृत्तिं पूर्वाचार्याः सञ्चिक्षिपुः। पूर्वाचार्याः नाम के इति चेत् तत्र पूर्वाचारी शब्देन द्रविडभाष्यकार्यादयः विवक्षिताः तन्मतानुसारेण सूत्राक्षराणि व्याख्यास्यन्ते। द्रविडभाष्यमिति छान्दोग्योपनिषदः वाक्यमिति एकं व्याख्यानमस्ति। तद्भाष्यं द्रविडभाष्यम्। वाक्यकारस्य नाम ब्रह्मनन्दिः इति नाम। तत्र सर्वोऽपि अस्मत्सिद्धान्तः वर्तते। सः सिद्धान्तः बोधायन रीतिम् अनुसरति, परन्तु संक्षेपेण अस्ति। ते सूत्रव्याख्यानार्थम् आगताः, छान्दोग्योपनिषद्व्याख्यानार्थम् आगताः। अस्माभिः किं क्रियते? संक्षेपोऽपि नापेक्षितः अस्माकं। बोधायनकृता वृत्तिः अत्यन्तं विस्तीर्णा, सुगमा नास्ति। अतः सूत्राक्षराणि पूर्वाचार्यरीतिम् अनुसृत्य व्याख्यास्यन्ते। सूत्राक्षराणि महान् विचारः। सूत्राक्षराणि इति सूत्राणि व्याख्यास्यन्ते। सूत्राक्षराणि इति अक्षरशः वयं सूत्ररीतिम् अनुसरामः। शङ्कराचार्येण किं कृतम्? आनन्दमयोऽभ्यासादित्यत्र प्रथमतः वृत्तिकाररीत्या व्याख्यानं विधाय अनन्तरं ब्रह्मपुच्छं प्रतिष्ठा इत्यस्ति। पुच्छं ब्रह्मैव, तत्र भवति। पुच्छमेव ब्रह्म, आनन्दमयः न ब्रह्म इति समतं व्याख्यातं। समतम् उक्त्वा सूत्रसङ्गमनं कर्तव्यं किल। आनन्दमयोऽभ्यासः इति केषाञ्चित् सूत्राणाम् अर्थवर्णनं कृत्वा एवं सूत्राणि भवद्भिः द्रष्टव्यानि इति। तत्र सूत्राणां यथावत् अर्थवर्णने निर्भरो नास्ति तेषाम्। उपनिषदर्थवर्णनं तत्र मया सम्यक् क्रियते इति तेषाम् अभिप्रायः। उपनिषदर्थवर्णनं क्रियते, तदनुसारेण सूत्राणि नेतव्यानि यदि न भवन्ति तर्हि सूत्राणि तत्र स्थाप्यन्ताम्। तेषां रीतिः। अस्माकं रीतिः तथा नास्ति। भगवतः रीतिस्तावत् अक्षरशः बोधायनवृत्त्यनुसारः। अतएव श्रुतप्रकाशिकायां किम् उक्तम्? इह च वृत्तेन अनुसारात् प्रतिज्ञातः इति। इतः परं सूत्रम् अथातो ब्रह्मजिज्ञासा।